ओम नमो भगवते वासुदेवाय। प्रथम स्कंध त्रयोदशोऽध्यायः। सूत उवाच विदुरस्तीर्थयात्रायां मैत्रेयाद् आत्मनो गतिं ज्ञात्वा गाद्धास्तिनपुरं तया वाप्तविवित्सितः। यावतः कृतवान् प्रश्नान् छत्ता कौसारवाग्रतः जातैकभक्तिर्गोविन्दे तेभ्यश्चोपररामः। तं बन्धुमागतं दृष्ट्वा धर्मपुत्रः सहानुजः धृतराष्ट्रो युयुत्सुश्च सूतसारद्वतः प्रथा गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपी अन्याश्च जामय पाण्डुर्ज्ञातयः ससुता स्त्रियः। प्रत्युग्जग्मुः प्रहर्षेण प्राणं तन्व एवागतम् अभिसंगम्य विधिवत् परिष्वङ्गाभिवादनैः। मुमुचुः प्रेम वाष्पौघं विरहोत्कण्ठ्यकातरः राजा तमर्हायाञ्चक्रे कृताशन परिग्रहम्। तं भुक्तवन्तं विश्रान्तम् आसीनं सुखमासने प्रश्रयावनतो राजा प्राह तेषां च शृण्वताम्। युधिष्ठिर उवाच अपि स्मरथ नो युष्मत् पच्छच्छाया समेधितान् विपद्गणाद् विषाग्न्यादेर्मोचिता यत्समात्रकः कया वृत्त्या वर्तितं वश्चरद्भीक्षितमण्डलं तीर्थानि क्षेत्रमुख्यानि सेवितानीह भूतले। भवद्विधा भागवतास्तीर्थभूताः स्वयं विभो तीर्थीकुर्वन्ति तीर्थानि स्वान्तहस्तेन गदाभृता। अपि न सुहृदस्तात बान्धवा कृष्णदेवतः दृष्ट्वा सुता वा यदवः स्वपुर्यां सुखमासते। इत्युक्तो धर्मराजेन सर्वं तत्समवर्णयत् यथानुभूतं क्रमशो विना यदुकुलच्छयम्। नन्वप्रियं दुर्विषहं नृणां स्वयमुपस्थितं नावेदयत्स करुणो दुःखितान् दृष्टुमक्षमः। कञ्चित्कालमथावात्सीत् सत्कृतो देववत्सुखं भ्रातुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषां प्रीतिमावहन्। अबिभ्रदर्यमादण्डं यथावदगकारिषु यावद्दधार शूद्रत्वं शापाद्वर्षशतं यमः। युधिष्ठिरो लब्धराज्यो दृष्ट्वा पौत्रं कुलन्धरं भातृभिर्लोकपालाभैर्मुमुदे परया श्रिया। एवं गृहेषु सक्तानां प्रमत्तानां तदीहया अत्यक्रामदविज्ञातः कालः परमदुस्तरः। विदुरस्तदभिप्रेत्य धृतराष्ट्रमभाषत राजन्निर्गम्यतां शीघ्रं पश्येदं भयमागतम्। प्रतिक्रिया न यस्येह कुतश्चित् कर्हिचित् प्रभो स एव भगवान् कालः सर्वेषां न समागतः। येन चैवाभिपन्नोऽयं प्राणैः प्रियतमैरपि जनः सद्यो वियुज्येत किमुतान्निर्धनादिभिः। पितृभ्रातृसुहृत्पुत्रा हतास्ते विगतं वय आत्मा च जरया ग्रस्त परगेहमुपाशसे। अन्धपुरैव बधिरो मन्दप्रज्ञश्च साम्प्रतं विशीर्णदन्तो मन्दाग्निः सरागकफमुद्वहन्। अहो महीयसी जन्तुर्जीविता सा यथा भवान् भीमापवर्जितं पिण्डम् आदत्ते गृहपालवत्।
अग्निर्निसृष्टो दत्तश्च गरोदाराश्च दूषिताः हृतं क्षेत्रं धनं येषां तद्दत्तैरशुभिः क्रियत् तस्यापि तव देहोऽयं कृपणस्य जिजीविषुः परित्यनिच्छतो जीर्णो जरया वाशसि इव गतस्वार्थमिमं देहं विरक्तो मुक्तबन्धनः अविज्ञातगतिर्जय्यात् स वै धीर उदाहृतः य स्वकात् परतो वेह जातनिर्वेद आत्मवान् हृदि कृत्वा हरिं गेहात् प्रव्रजेत् स नरोत्तमः अथोदीचिं दिशं यातु स्वैरज्ञातगतिर्भवान् इतोर्वाक्प्रायसः कालः पुंसां गुणविकर्षणः एवं राजा विदुरेणानुजेन प्रज्ञाचक्षुर्बोधित आजमीढः छित्त्वा स्वेषु स्नेहपाशान् दृढिम्नो निश्चक्राम भ्रातृसन्दर्शिताध्वा पतिं प्रियान्तं सुबलस्य पुत्री पतिव्रता चानुजगाम साध्वी हिमालयं न्यस्तदण्डप्रहर्षं मनस्विनामिव सत्सम्प्रहारः अजातशत्रुकृत मैत्रो हुताग्निर्विप्रान्नत्वा तिलगो भूमिरुक्महि गृहं प्रविष्टो गुरुवन्दनाय न चापश्यत् पितरौ शौवलीं च तत्र सञ्जयमाशीनं पप्रच्छोद्विग्नमानसः गावल्गळे क्व नस्तातो वृद्धो हीनश्च नेत्रयोः अम्बा च हतपुत्रार्ता पितृभ्य क्व गतः स्वहत् अपि मय्यकृतप्रज्ञे हतबन्धुः शभार्यया आशंसमानः शमलं गङ्गायां दुःखितोपतत् पितर्युपरते पाण्डौ सर्वान्नः सुहृदशिशून् अरक्षतां व्यसनतः पितृभ्यौ गतावितः सूत उवाच कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः आत्मेश्वरमचक्षाणो न प्रत्याहाति पीडितः विमृज्याश्रूणिपाणिभ्यां विष्टभ्यात्मानमात्मना अजातशत्रुं प्रत्यूचे प्रभुः पादावनुस्मरन् संजय उवाच नाहं वेद व्यवसितं पितृर्वः कुलनन्दन गान्धार्या वा महाबाहो मुषितोऽस्मि महात्मभिः अथा जगाम भगवान् नारदः सह तुम्बुरुः प्रत्युत्थायाभिवाद्याः सानुजोऽभ्यर्चयन्निव युधिष्ठिर उवाच नाहं वेद गतिं पितृर्भगवन् क्व गतावितः अम्बा वा हतपुत्रार्ता क्व गता च तपस्विनी कर्णधार इवापारे भगवान् पारदर्शकः अथावभाषे भगवान् नारदो मुनिषत्तमः मा कञ्चन शुचो राजन् यदीश्वरवशं जगत् लोकाः शपाला यस्य मे वहन्ति बलिमीशितुः स संयुनक्ति भूतानि स एव वियुनक्ति च यथा गावो नसे प्रोतात् तन्त्यां बद्धाश्च दामभिः वाक्तन्त्यां नामभिर्बद्धा वहन्ति बलिमीशितुः यथा क्रीडोपस्कराणां संयोग विगमाविह इच्छया क्रीडितुः स्यातां तथैवेशिच्छया नृणाम् यन्मन्यसे ध्रुवं लोकम् अध्रुवं वा न चोभयं सर्वथा नहि शोच्यास्ते स्नेहादन्यत्र मोहजात्
तस्माज्जय्यङ्गवैक्लव्यम् अज्ञानकृतमात्मनः कथं त्वनाथः कृपणा वर्तेरस्ते च मां विना कालकर्मगुणाधीनो देहोऽयं पाञ्चभौतिकः कथमन्यास्तु गोपायेत् सर्पग्रस्तो यथा परम् अहस्तानि सहस्तानाम् अपदानि चतुष्पदां फल्गूनि तत्र महतां जीवो जीवस्य जीवनम् तदिदं भगवान् राजन् एक आत्मात्मनां स्वदृक् अन्तरोऽनन्तरो भाति पश्यतं माययोरुधा सोऽयमद्य महाराज भगवान् भूतभावनः कालरूपोऽवतीर्णोऽस्याम् अभावाय सुरद्विषाम् निष्पादितं देवकृत्यम् अवशेषं प्रतीच्छते तावद्यूयमवेच्छध्वं भवेद्यावदिहेश्वरः धृतराष्ट्रः सभार्त्रा गान्धार्या च स्वभार्यया दक्षिणेन हिमवत् ऋषीणामाश्रमं गतः स्रोतोभिः सप्तभिर्या वै स्वर्धुनी सप्तधा व्यधात् सप्तानां प्रीतये नाना सप्तस्रोतः प्रचक्षते स्नात्वानुशवनं तस्मिन् हुत्वा चाग्निं यथा विधि अब्बच्छ उपशान्तात्मा स आस्ते विगतैषणः जितासनो जितश्वासः प्रत्याहृतषडिन्द्रियः हरिभावनया ध्वस्त रजः सत्त्वतमोमलः विज्ञानात्मनि संयोज्य क्षेत्रज्ञे प्रविलाप्यतं ब्रह्मण्यात्मानमाधारे घटाम्बरमिवाम्बरे ध्वस्तमाया गुणोदर्को निरुद्ध करणाशयः निवर्तिताखिलाहार आस्ते स्थाणुरिवाचलः तस्यान्तरायो मयिवाबुः सन्न्यस्ताखिलकर्मणः स वा अद्यतनाद्राजन् परतः पञ्चमेहनि कलेवरं हास्यति स्वं तच्च भस्मी भविष्यति दह्यमानेऽग्निभिर्देहे पत्युः पत्नी सहोटजे बहिः स्थितास्पतिं साध्वी तमग्निमनुवेक्ष्यति विदुरस्तु तदाश्चर्यं निशाम्य कुरुनन्दन हर्षशोकयुतस्तस्माद् गन्तातीर्थनिषेवकः इत्युक्त्वाथारुहत्स्वर्गं नारदः सह तुम्बुरुः युधिष्ठिरो वचस्तस्य हृदि कृत्वा जहाच्छुचः। इति जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथम स्कन्धे नैमिषीयोपाख्याने त्रयोदशोत्सव श्रीकृष्णार्पणम् अस्तु।